अथ गजेन्द्रमोक्षस्तोत्र श्रीशुक उवाच। एवं व्यवसितो बुद्ध्या समादाय मनोहृदि जजाप परमं जाप्यं प्राग्जन्मन्यनुशिक्षितं। गजेन्द्र उवाच। ॐ नमो भगवते तस्मै यत एतच्चिदात्मकं पुरुषायादिबीजाय परेशाय धीमहि यस्मिन्निदं यतश्चेदं येनेदं यैदं स्वयं योऽस्मात् परस्माच्च परस्तं प्रपद्ये स्वयंभुवं यः स्वात्मनीदं निजमायार्पितं क्वचिद्विभातं क्वचतोत्तिरोहितम् अवैधदृक्साक्ष्यभूयं तदीक्षते स आत्ममूलो गतुमां परात्पर कालेन पञ्चत्वमितेषु कृत्स्नशो लोकेषु पालेषु च सर्वहेतुषु तमस्तदासीद् गहनं गभीरं यस्तस्य पारे विराजते विभु न यस्य देवा ऋषयः पदं विदुर्जन्तु पुनः कोऽर्हति गन्तुमीरितुं यथा नटस्य पृथिवीर्विचेष्टतो दुरत्ययानुक्रमणः समावतो दिदृक्षो यस्य पदं सुमङ्गलं विमुक्तसङ्गाः मुनयः सुसाधवः चरन्त्य लोकव्रतमं व्रणं वने भूतात्मभूता सुहृदः समे गति न विद्यते यस्य जन्मकर्म वा न नामरूपे गुणदोषे एव वा तथापि लोकाप्यसम्भवाय यत् स्वमाययातान्यनुकालमुच्यते तस्मै नमः परेशाय ब्रह्मणेऽनन्तशक्तये अरूपाय नमः आश्चर्यकर्मणे नमः आत्मप्रदीपाय साक्षिणे परमात्मने नमो गिरां विदुराय मनसश्चेतसामपि सत्त्वेन प्रतिलभ्याय नैष्कर्मेण विपश्चिता नमः कैवल्यनाथाय निर्वाणसुखसंविदे नमः शान्ताय घोराय मूढाय गुणधर्मिणे निर्विशेषाय साम्याय नमो ज्ञानघनाय च क्षेत्रज्ञाय नमस्तुभ्यं सर्वाध्यक्षाय साक्षिणे पुरुषात्मूलाय मूलप्रकृतये नमः सर्वेन्द्रियगुणद्रष्टे सर्वप्रत्ययहेतवे असत्ताच्छाय योक्ताय सदाभासाय ते नमः नमो नमस्तेऽखिलकारणाय निष्कारणाय अद्भुतकारणाय सर्वागमाम्नाय महार्णवाय नमो वर्गाय परायणाय गुणारनिच्छन्नचिदुष्मपाय तत्स्वविस्फुरितमानसाय नैष्कर्म्यभावेन विवर्जितागम स्वयं प्रकाशाय नमस्करोमि मादृक्प्रपन्नपशुपाशविमोक्षणाय मुक्ताय भूरिकरुणाय नमोलयाय स्वांशेन सर्वतनुभृन्मनसि प्रतीतप्रत्यक्तृषे भगवते ब्रूते नमस्ते आत्मात्मजाप्तगृहभित्तजनेषु सक्ते दुष्प्रापनाय गुणसङ्गविवर्जिताय मुक्तात्मविस्वहृदये परिभाविताय ज्ञानात्मने भगवते नमः ईश्वराय यं धर्मकामार्थविमुक्तिकामा भजन्त इष्टां गतिमाप्नुवन्ति किन्त्वाशिशोरात्यपि देवमव्ययं करोतु मेदभ्रतयो विमक्षणम् एकान्तिनो यस्य न कञ्चनार्थं वाञ्छन्ति ये वै भगवत्प्रपन्नाः अत्यद्भुतं तच्चरितं सुमङ्गलं गायन्तः आनन्दसमुद्रमग्नाः तमक्षरं ब्रह्म परं परेशमव्यक्तमाध्यात्मिकयोगगम्यम् अतीन्द्रियं सूक्ष्ममेवातिदूरमनन्तमाद्यं परिपूर्णमीडे यस्य ब्रह्मादयो देवा वेदा लोकाश्चराचराः नामरूपविभेदेन फलक्रियाचकलया कृताः यथार्चिषोऽग्नेः सवितुर्गभस्तयो निर्यान्ति सह्यान्त्यसकृत्स्वरोचिषा तथा यतोऽयङ्गुणसम्प्रवाहो बुद्धिर्मणाखानि शरीरसर्गा स वै न देवासुरमर्त्यतिर्यं न स्त्री न षण्डो न पुमान् न जन्तु नायङ्गुणकर्म न सन्न चासन्निषेधशेषो जयतादशेष जिजीविषेणाहमिहामुया किमन्तर्बहिश्चावृतये भयोन्या इच्छामि कालेन यस्य विप्लवस्तस्यात्मलोकावरणस्य मोक्षं सोऽहं विश्वसृजं विश्वमविश्वं विश्ववेदसं विश्वात्मानमजं ब्रह्म प्रणतोऽस्मि परं पदं योगरन्दितकर्माणो हृदि योगविभाविते योगिनोऽयं प्रपश्यन्ति योगेशन्तन्नतोऽस्म्यहं नमो नमस्तुभ्यसमसह्यवेगक्षत्रित्रयाय अखिलधिगुणाय प्रपन्नपालाय दुरन्तशक्तये कदीन्द्रियाणामनवाप्यवर्त्मने नायं वेद स्वमात्मानं यच्छक्त्याहन्धिया हतं तं दुरत्ययमाहात्म्यं भगवन्तमितोऽस्म्यहं श्रीशुक उवाच। एवं गजेन्द्रमुपवर्णितनिर्विशेषं ब्रह्मादयो विविधलिङ्गभिधाभिमानः नैते यदोपसस्रुपुरनिखिलात्मकत्वात् तत्राखिलामरमयो हरिराविरासीत् तं तद्पदार्थमुपलभ्य जगन्निवासः स्तोत्रं निशम्य दिविजये सह संस्तुवद्भिः छन्दोमयेन गरुडेन समूयमानश्चक्रायुधोऽभ्यगमदाशु यतो गजेन्द्र सोऽन्तःसरस्युबलेन रुहुबलेन गृहीतार्तो दृष्ट्वा गरुत्मतीहरिमुखमुपात्तचक्रम् उत्क्षिप्य साम्बुजकरं गिरमाह कृच्छ्रा नारायणाखिलगुरो भगवन्नमस्ते तं वीक्ष्य पीडितमजः सहसावतीर्य सग्राहमाशु सरसः कृपयोज्जहार ग्राहाद्विपाटितमुखादरिणा गजेन्द्रं सम्पश्यतां हरिरमुमुच दुस्त्रियाणाम् इति श्रीगजेन्द्रमोक्षस्तोत्रं सम्पूर्णम्।